दानौ कान्ता भवान् मनसगोचरसौ कुमार्यौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये लक्ष्मी महीतदनुरूप निजानुभावनीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये नित्यानमर्पिति शिवादिकिरीटकोटिः प्रद्युक्तदीप्तनवरत्नमहः प्ररोहैः नीराजनाविधिमुदारमुपाददानौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये विष्णोपदे परम इत्युदितः प्रशंसौ यौ मध्ववुत्स इति भोग्यतयाभ्युपातौ भूयस्ततेति तव पाणितलः प्रदिष्टौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति।